अथ त्रयोविंशः सर्गः। इति ब्रुवति रामे तु लक्ष्मणोऽधसि रामुः। श्रुत्वा मध्यं जगामेव मनसा दुःखहर्षयोः। तदा तु भक्त्वा भ्रुकुटीं भ्रुवोर्मध्ये नरर्षभः। निःश्वासमहासर्पो विलस्त इव रोषितः। तस्य दुष्प्रतिवीक्षं तद्भ्रुकुटीसहितं तदा बभौ क्रुद्धस्य सिंहस्य मुखस्य सदृशं मुखम्। अग्रहस्तं विधून्वंस्तु हस्तीहस्तमिवात्मनः। तिर्यगोध्वं शरीरे च पातयित्वा शिरोधराम्। अग्राक्ष्णा वीक्षमाणस्तु तिर्यग्भ्रातरमब्रवीत्। अस्तानि सम्प्रभो यस्य जातो वै सुमहानयम्। धर्मदोषप्रसङ्गेन लोकस्यानतिशङ्कया। कथमेतदसम्भ्रान्त त्वद्विधो वक्तुमर्हति। यथा दैवमशौण्डीरं शौण्डीरक्षत्रियर्षभा। किन्नाम कृपणं दैवमसक्तमभिशंससि। पापयोस्ते कथं नाम तयोस्साङ्कन विद्यते। सन्ति धर्मोपधाकश्लक्ष्णा धर्मात्मन् किं न बुध्यसे। तयोः सुचरितं स्वार्थं साक्षात् परिजिहीर्षतोः। यदि नैवं व्यवसितं स्याद्धि प्रागेव राघव। तयोः प्रागेव दत्तश्च स्यात्वरः प्रकृतश्च सः। लोकविद्विष्टमारब्धं त्वदन्यस्याभिषेचनं। नो सखी सखितुं वीर तत्र मे क्षन्तुमर्हसि। येनेयमागता त्वयिदं तव बुद्धिर्महामते। स हि धर्मो मम त्वेष्यः प्रसङ्गाद्यस्य मुह्यसि। कथं त्वं कर्मणा सक्तः कैकेयी वशवर्तिनः। करिष्यसि पितुर्वाक्यमधर्मिष्टं विगर्हितं। यद्ययं किल्बिषाद्भेदः कृतोऽप्येवं न गृह्यते। जायते तत्र मे दुःखं धर्मसङ्गश्च गर्हितः। मनसापि कथं कामं कुर्यास्त्वं कामवृत्तयोः। तयोस्त्वहितयोर्नित्यं शत्रो पितृभिधानयोः। यद्यपि प्रतिपत्तिस्ते दैवी चापि तयोर्मतं। तथाप्युपेक्षणीयं ते न मे तदपि रोचते। विक्लबो वीर्यहीनो यः सदैवमनुवर्तते। वीराः सम्भावितात्मानो न दैवं पर्युपासते। दैवं पुरुषकारेण यः समर्थः प्रभादितुं। न दैवेन विपन्नादः पुरुषः सोऽवसीदति। द्रक्ष्यन्ति त्वद्य दैवस्य पौरुषं पुरुषस्य च। दैवमानुषयोरद्य व्यक्ता व्यक्तिर्भविष्यति। अद्य मत्पौरुषकथं दैवं द्रक्ष्यन्ति वै जनाः। यद्दैवादागतं तेद्य द्रष्टुं राज्याभिषेचनम्। अत्यङ्कुशमिवोद्धामं गजं मदबलोत्ततं। प्रधावितमहं दैवं पौरुषेण निवर्तये। लोकपालाः समस्तास्ते नाद्य रामाभिषेचनं। न च कृत्स्नास्त्रयो लोका विहन्युः किं पुनः पिता। यैर्निवासस्तवारण्ये मिथो राजन् समर्थितः। अरण्ये ते निवस्यन्ति चतुर्दश समास्तथा। अहं तदासां चेष्यामि पितुस्तस्याश्च यादवान्
अभिषेकविघातेन पुत्रराज्याय वर्तते मत्मलेन विरुद्धाय न स्यात् दैवबलं तथा प्रभविष्यति दुःखाय यथोग्रं पौरुषं मम ऊर्ध्वं वर्षसहस्रान्ते प्रजापाल्यमनन्तरम् आर्यपुत्राः करिष्यन्ति वनवासं गति त्वयि पूर्वराजर्षिवृत्या हि वनवासो विधीयते प्रजा निक्षिप्य पुत्रेषु पुत्रवत् परिपालने सचेद्राजन्यन्येकाग्रे राज्यविभ्रमशङ्कया नैवमिष्टसि धर्मात्मन् राज्यं रामत्वमात्मनि प्रतिजाने च ते वीर मा भुवं वीरलोकभाक् राज्यं च तव रक्षेयमहं वेलेव सागरम् मङ्गलैरभिषिञ्चस्व तत्र त्वं व्यापृतो भव अहमेको महीपालानलं वारयितुं फलात् न शोभार्दाविमौ बाहू न धनुर्भूषणाय मे नासिराबन्धनार्थाय न सराः स्तम्भहेतवः अमित्रदमनार्थं मे सर्वमेतश्चतुष्टयम् न चाहं कामयेत्यर्थं यस्याश्चतुर्मतो मम असिना तीक्ष्णधारेण विद्युश्चलितवर्चसा प्रगृहीतेन वै शत्रुं वज्रिनं वा न कल्पये खड्गे निष्पिष्टैर्गहनादुश्चरा च मे हस्त्यस्वनरहस्तोरुशिरोभिर्भविता मही खड्गधारा हता वेद्य दीप्यमाना इवात्रयः पतिष्यन्ति द्विपा भूमौ मेघा इव सविद्युतः बद्धगोधाङ्गुलित्राणे प्रगृहीतसरासने कथं पुरुषवाणी स्यात् पुरुषाणां मयि स्थिते बहुभिश्चैकमत्यसन्नीकेन च बहून् जनान् विनियोक्ष्याम्यहं बाणान् नृवाजिगजमर्मसु अध्यमेस्त्रप्रभावस्य प्रभावः प्रभविष्यति राज्ञश्चाप्रभृतां कर्तुं प्रभुत्वं च तव प्रभो अत्यचन्दनसारस्य केयूरामोक्षणस्य च वसूनां च विमोक्षस्य सुहृदं पालनस्य च अनुरूपा विमौ बाहू रामकर्म करिष्यतः अभिषेचन विघ्नस्य कतॄणां ते निवारणे ब्रवीहि कोऽद्यैव मया वियुज्यतां तवा सुहृत्प्राणयस्य सुहृजनैः यथा तवेयं वसुधावसे भवे तथैव मां साधि तवास्मि किङ्करः विमृज्य बाष्पं परिसन्तव्य चासकृत्सलक्ष्मणं राघववंशवर्धनः उवाच पित्रे वचने व्यवस्थितं निभूतमामीश हि सौम्यसत्पथः इत्यार्षे श्रीमद् रामायणे आदिकाव्ये अयोध्याकाण्डे 23 सर्गः।